अथ चतुर्थोऽध्याय ध्यानं कालाभ्रावां कटा अक्षेररिकुलभयदां मौलिबन्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करे हृद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिव्रतां सेवितां सिद्धिकामेः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहते अतिवीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टवो प्रणतिनं ऋषिरो दरांसा वाग्मिः प्रहर शपु लकोद्गमचारुदेहा देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतः समविदधातु शुभानिशानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हर्ष च नहि वक्तुमलम्बलं च सा चण्डिका खिलजगत्परिपालनाय नाशाय च शुभभयस्यमतिं करोतु। या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तामत्वां नतःस्मपरिपालय देवि विश्वं किं वर्णयामतव रूपमचिन्त्यमेतत् किं चाति वीर्यमसुर अक्षयकारी भूरि किं चाहवे सुचरितानि तवाद्भुतानि सर्वेषु देवयसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मोक्षेषु देवी स्वाहा शिवे पितृगणस्य च तृप्तिहेतु रुच्यार्यसेत् वमत एव जने स्वधा च या मुक्तिः तुरविचिन्तयमहाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारेः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलघर्यजुषां निधानमुद्गीथरं यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्तां च सर्वजगतां परमार्तिहन्त्री मेधासि विविदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहयदये क्रकृताधिवासा गौरी त्वमे वशशिमौलिकृतप्रतिष्ठा ईषत्सः सममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहतमात् रुषां तथापि वक्त्रं विलोक्य सहसा महिषासुरेण
दृष्ट्वा तु देवीकुपितं भ्रुकुटिकरालमुद्यच्य शशाङ्कसदृशश्च छवियन्न सद्यः प्राणान् मुमोच महिषस तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीदपरमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमे तदधुने वयदस्तमेतन्निहितं बलं सुविपुलं महिषासुरस्य ते सममता जनपदेषु धनानि तेषां यशां सिनचसीदति धर्मवर्गः धन्यास्त एव निवृत्तात्मजभृत्यदारा येषां सदा युधयदा भवति प्रसन्ना धमर्याणि देवी सकलानि सदैव कर्माण यत्याद्रतः प्रतिदिनं सुकृते करोति स्वर्गं प्रयाचित ततो भवति प्रसादा लोकत्रये विफलदा ननु देवी तेन दुर्गे स्मृता हर्षिभीतिमशेषजन्तोः स्वस्थेः स्मृता मतिमतीव शुभं ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणा यशदा आर्द्रचित्ता एभिर्हतेर्जगदुपेति सुखं तथेते कुर्वन्तु न मनोरकायचिराय पापं सङ्ग्राममृत्युमधिगं यदिवं प्रयान्तु मतवैतुनु न महितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरा नरेषु यत् प्रहिणोषि शस्त्रं लोकान् प्रयन्तुरिपवो अपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वपि ते अतिसाध्वी खड्गप्रभा निकरविस्फुरणैस्तथोग्रेहे शूलाग्रक्रान्तिनिव हे न दृशो असुराणां यन्नागता विलयमं सुमदेन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तशमनं तव देवी शीलं रूपं तथे तद्विचिन्त्ययमतुल्यमन्येः वीर्यं च हन्त्रहयत देवपराक्रमाणां वेरिष्वपि प्रकटिते वदयात्वयेत्थं केनोपमा भवतु ते अस्य यपराक्रमस्य रूपं च शत्रुभयकारयतिहारिपुत्र चित्ते कृपा समरनिष्ठुरता च द्रष्टा तय्येव विवरदे भुवनत्रयेऽपि त्रैलोक्यमे तदखिलं रिपुनाशनेन त्रातमत्वया समरमूर्धनितेः अपि हत्वा नीता दिवं रिपुगणा भयमप्यपास्त मस्माकमुन्मनसुरा रिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गे न चाम्बिके घण्टास्वने नः पाहि चापज्यानिः वनेन च प्रात्यां रक्ष प्रतीचयां च चण्डिकेर अक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी
सौम्यानीया निरूपाणि त्रैलोक्ये विचरन्ति ते यानि चान्तर्यथघोराणि ते रक्षासमामस्तथा भुवम् खड्गशूल गदादीनि यानि चास्त्रा अणित्याम्बिके करपल्लवसङ्घीनि ते रश्मान्द्र अक्षसर्वतः ऋषिरुवाच एवमस्तुता सूर्यर्दिव्यैः कुसुमेर्नन्दनोद्भवे अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्योवाच व्रियतां त्रिदशा सर्वे अदस्मतोऽभिवाञ्छितं मम देवा ऊचुः भगवत्या कृतं सर्वं न कियचिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्तवयास्माकं महेश्वरी समस्मृता त्वं नो हिंसेताप रमापदः यश्च मतर्यः स तवेरेभिसत वामस्तोष्यत्यमलानने तस्य वितरदिवि भवेर्धनदारादिसम्पदां वृद्धये अस्मत् प्रसन्ना त्वं भवेतः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रय हितैषिणी पुनश्च गौरीदेहात् सा समुद्भूता यथाभवत् वधाय दुष्टदैत्यानां तथा शुम्भ निशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया आख्यातं यथावत् कथयामि ते ह्रीं ॐ जय जय मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे सत्या सन्तु यजमानस्य कामाः।